नमो नमः। आचार्य प्रथमवर्षस्य लघुशब्देन्दुशेखरस्य प्रथमपत्रस्य अस्यां द्वितीयायां कक्षायां भवतां समेषां स्वागतमस्ति। इतः पूर्वं प्रथमे पाठे भवन्तः मंगलाचरणम् अधीतं। पातंजले महाभाष्ये कृतभूरि परिश्रमः इति यद्मंगलाचरणं नागेशेन लिखितं तद्भवद्भिः सर्वैः अधीतम्। इदानीम् अस्मिन् द्वितीये पाठे वैयाकरणसिद्धान्तकौमुद्यां यद्मंगलाचरणमस्ति मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च इत्यत्र मुनित्रयम् इति यत् पदमस्ति तत्र द्वितीया विभक्ति कथं वर्तते इति भवन्तः पठिष्यन्ति। अथ च परिभाव्य इत्यस्य कः अर्थः वर्तते, कः अर्थः वर्तते इति एतत् सर्वं भवन्तः पठिष्यन्ति। अथ च वैयाकरणसिद्धान्तकौमुद्याः विषयः कः, अथ च प्रयोजनं च किम्, अथ च अधिकारी च कः वर्तते इति एतत् सर्वं भवन्तः अस्यां द्वितीयायां कक्षायां भवन्तः पठिष्यन्ति। मुनित्रयं नमस्कृत्य इति वैयाकरणसिद्धान्तकौमुद्याः मंगलाचरणमस्ति। अत्र सन्देहः जागर्ति यत् मुनित्रयम् इत्यत्र द्वितीया विभक्ति कथं, यतो हि एकं सूत्रमस्ति नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च। अनेन सूत्रेण उच्यते नमः पदस्य योगे चतुर्थी विभक्ति भवति, स्वाहा पदस्य योगे चतुर्थी विभक्ति भवति। नमः स्वस्ति स्वाहा स्वधा इति अत्र अस्मिन् सूत्रे यानि पदानि सन्ति तेषां समेषां पदानां योगे प्रतियोगिवाचकं यत् पदं भवति ततः चतुर्थी विभक्तिर्भवति। यथा हरये नमः, तर्हि मुनित्रयं नमस्कृत्य इत्यत्र नमः इति पदं वर्तते। तर्हि मुनित्रयम् इत्यनेन साकं नमः इत्यस्य योगः वर्तते। तर्हि मुनित्रयाय नमस्कृत्य इति कथं न उक्तं, मुनित्रयं नमस्कृत्य इति कथम् उक्तं, कथं नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च सूत्रेण अत्र चतुर्थी विभक्तिर्न भवति इति भवति सन्देहः, इति भवति जिज्ञासा। तस्याः जिज्ञासायाः निराकरणाय उच्यते उक्तमत्र लघुशब्देन्दुशेखरस्य मूले कारकविभक्तेर्बलवत्वात् द्वितीया। अयं भावः एका परिभाषा वर्तते उपपद विभक्तेः कारक विभक्तिर्बलीयसी। उपपद विभक्तेः कारक विभक्तिः बलवती भवति। उपपद विभक्ति या वर्तते ततः कारक विभक्ति बलीयसी भवति इति परिभाषायाः अर्थः वर्तते। तर्हि का नाम उपपद विभक्ति, का नाम कारक विभक्ति, तर्हि उच्यते क्रियाम् आश्रित्य जायमाना विभक्ति कारक विभक्ति, अथ च पदम् आश्रित्य जायमाना विभक्ति उपपद विभक्ति। तो क्रियाम् आश्रित्य जायमाना विभक्ति अत्र कर्मणि द्वितीया इत्यनेन द्वितीया विभक्ति वर्तते। तो द्वितीया विभक्ति कारक विभक्ति वर्तते। अथ च नमः स्वस्ति स्वाहा स्वधा अलम वसट योगाच्च सूत्रेण पदम आश्रित्य जायमाना विभक्ति या चतुर्थी विभक्ति वर्तते, सा चतुर्थी विभक्ति उपपद विभक्ति वर्तते। अतः उपपद विभक्तेः कारक विभक्तिर्बलीयसी भवति। तो कारक विभक्ति द्वितीया विभक्ति वर्तते, अतः कारक विभक्तिर्बलवत्वात् अत्र द्वितीया विभक्ति वर्तते। कथं कर्मणि द्वितीया इत्यनेन विधीयमाना विभक्ति द्वितीया विभक्ति कारक विभक्ति, तर्हि उच्यते कि कर्मणि द्वितीया विभक्ति विधीयते
और कर्म संज्ञा भवति कर्तुरीप्सितमं कर्म इति सूत्रेण। कर्तुरीप्सितमं कर्म इति सूत्रेण कर्तृवृत्ति व्यापार जन्य फलाश्रयत्वेन ऐच्छिकोद्देश्यताश्रयः च भवति तदेव कर्म भवति। तर्हि कर्तृवृत्ति व्यापार द्वारक एव कर्म संज्ञा भवति। तर्हि कर्म संज्ञायां क्रियायाः आवश्यकता भवति, व्यापारस्य आवश्यकता भवति। अतएव दीक्षितेन सिद्धान्तकौमुद्यां मूले लिखितं कर्तुरीप्सितमं कर्म इति सूत्रस्य अर्थः लिखितः कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्म संज्ञं स्यात्। तर्हि क्रियायाः आवश्यकता भवति, कर्मसंज्ञायां क्रियायाः आवश्यकता भवति। अतः कर्मणि जायमाना या विभक्ति भवति सा विभक्ति कारक विभक्ति भवति। कर्मसंज्ञा क्रियाद्वारिका भवति, क्रियाद्वारिका कर्मसंज्ञा और कर्मणि च द्वितीया इत्यनेन विधीयते। अतः कर्मणि द्वितीया इत्यनेन विधीयमाना द्वितीया विभक्ति कारक विभक्ति कारक विभक्ति वर्तते। अतः मुनित्रयम् इत्यत्र कर्मणि द्वितीया इत्यनेन कारक विभक्तिर्बलवत्वात् द्वितीया विभक्तिर्भवति। उपपद विभक्ति पदमाश्रित्य में जायमाना विभक्ति उपपद विभक्ति। नमः पद योगे द्वितीया चतुर्थी विभक्ति भवति, स्वाहा पद योगे चतुर्थी विभक्ति भवति। अतः पदस्य योगे इयं विभक्ति नमः स्वस्ति स्वाहा सुधा अलम वसट योगाच्चेत् सूत्रेण विधीयमाना या चतुर्थी विभक्ति वर्तते सा चतुर्थी विभक्ति उपपद विभक्ति अस्ति। तर्हि उपपद रूपा या चतुर्थी विभक्ति वर्तते ततः कर्मणि द्वितीया इत्यनेन या द्वितीया विभक्ति वर्तते सा द्वितीया विभक्ति बलीयसी अस्ति। अतः कारक विभक्तिर्बलवत्वात् अत्र द्वितीया विभक्ति वर्तते। इदानीम् उच्यते कि परिभाव्य इत्यस्य कः अर्थः। तर्हि उच्यते तदुक्तिः परिभाव्य च। तदुक्तिः परिभाव्य च इत्यत्र तत्पदेन कस्य ग्रहणं। तर्हि तत्पदेन अत्र प्राचां वैयाकरणानामपि ग्रहणं कर्तुं शक्यते, अथ च मुनित्रयस्यापि ग्रहणं कर्तुं शक्यते। तत्शब्दस्य बुद्धिस्थपरामर्शकत्वात् यदि तत्शब्देन प्राचां वैयाकरणानां ग्रहणं क्रियते तर्हि परिभाव्य इत्यस्य अर्थो भवति तिरस्कारं कृत्वा। तर्हि तदुक्तिः अर्थात् प्राचामुक्ति तिरस्कृत्य। तर्हि प्राचीना ये वैयाकरणा वर्तन्ते तेषाम् उक्तिः तिरस्कृत्य। तथा च यदि तत्शब्देन मुनित्रयस्य ग्रहणं भविष्यति तर्हि परिभाव्य इत्यस्य अर्थो भविष्यति विचार्य। तर्हि मुनित्रयस्य उक्तिः विचार्य। तर्हि तदुक्तिः परिभाव्य च इत्यस्य तदुक्तिः इत्यस्य प्राचाम् उक्तिः इत्यपि अर्थः कर्तुं शक्यते, मुनित्रयस्य उक्तिः इत्यपि अर्थः कर्तुं शक्यते। यदि तत्शब्देन प्राचीनानां वैयाकरणानां ग्रहणं प्राचां वैयाकरणानां ग्रहणं तर्हि परिभाव्य इत्यस्य तिरस्कृत्य अर्थः कर्तव्यः। तर्हि प्राचां वैयाकरणानाम् उक्तिः तिरस्कृत्य। यदि तत्शब्देन मुनित्रयस्य ग्रहणं क्रियते तर्हि तर्हि परिभाव्य इत्यस्य विचार्य अर्थः कर्तव्यः। तर्हि तदुक्तिः मुनित्रयस्य उक्तिः विचार्य इत्यनेन प्रकारेण
अर्थः कर्तव्यः। तर्हि तदुक्तिः परिभाव्य च तदेव नागेशः लिखति। इदानीं पङ्क्तिं श्रावयामि। पङ्क्तेः भावः प्रकाशितः तदेव उच्यते। तच्छब्दस्य लिखति नागेशभट्टः पङ्क्तिं लिखति। तच्छब्दस्य बुद्धिस्थपरामर्शकत्वात् प्राचामुक्तिः तिरस्कृत्य इत्यर्थः। अर्थात परिभाव्यस्य तिरस्कृत्य अर्थः कर्तव्यः। यदि तत्शब्देन प्राचां वैयाकरणानां ग्रहणं तर्हि प्राचामुक्तिः तिरस्कृत्य इत्यर्थः भवति तदुक्तिः परिभाव्यस्य। यदि तत्शब्देन मुनित्रयस्य ग्रहणं तर्हि मुनित्रयोक्तिः विचार्य इत्यर्थो वा तदेव लिखितं कि मुनित्रयोक्तिः विचार्य इत्यर्थो वा। इदानीम् उच्यते कि कोशः वदति। इदानीं सन्देहः जागर्ति कि परिभाव्य इत्यस्य विचार्य इत्यर्थः कृतः। यदा तत्पदेन मुनित्रयस्य ग्रहणं तदानीं परिभाव्य इत्यस्य विचार्य अर्थः कृतः। तर्हि कोशः वदति परिभावस्तिरस्क्रिया। तर्हि परि उपसर्गपूर्वक भूधातोः तिरस्काररूपः अर्थो भवति। तर्हि तिरस्काररूपः अर्थः यदि भवति तर्हि विचार्य इत्यर्थः कथं कृतः भवद्भिः। तदानीम् उच्यते कि धातूनाम् अनेकार्थत्वात् कि धातवः अनेकार्थकाः भवन्ति इति नियमः वर्तते कि धातूनाम् अनेकार्थत्वं धातवः अनेकार्थकाः भवन्ति। तर्हि तदेव लिखति अत्र नागेशः कि परिभावस्तिरस्क्रिया इति कोशात् तिरस्कारार्थकस्य परिभावस्तिरस्क्रिया इति कोशात् ज्ञायते यत् परि उपसर्गपूर्वक भूधातोः तिरस्कार अर्थः भवति। किन्तु धातोः विचारार्थकत्वेपि किञ्चित् बाधकं नास्ति। कथं बाधकं नास्ति? ततो हि धातूनाम् अनेकार्थत्वम् इति नियमः वर्तते। धातूनाम् अनेकार्थत्वात् इति नियमः स्वीकारेण विचारार्थ परिभाव्य इत्यस्य विचार्य इत्यर्थकरणेपि किञ्चित् बाधकं नास्ति इति नागेशः लिखति। नागेशेन लिखितम्। अतएव अर्थात् परिभाव्य इत्यस्य विचार्य इत्यर्थ स्वीकारादेव अतएव इत्यस्य अर्थः अतएव परौ भुवो अवज्ञाने इति संगच्छते। परौ भुवो अवज्ञाने परि उपसर्गपूर्वक भूधातोः घय प्रत्ययो भवति। अवज्ञाने अर्थे अवज्ञान शब्दस्य तिरस्कार अर्थ तिरस्कार रूप अर्थ। तर्हि अवज्ञाने अर्थे एव परि उपसर्गपूर्वक भूधातोः प्रत्ययः भवति। प्रत्ययः विधीयते अनेन सूत्रेण। तर्हि घय प्रत्ययः विधीयते। अवज्ञाने अर्थे घय प्रत्ययः विधीयते यदि तर्हि यदि परि उपसर्गपूर्वक भूधातोः अवज्ञान अर्थः एव भवति तर्हि अवज्ञान इति विशेषणस्य आवश्यकता नास्ति। तर्हि परौ भुवो अवज्ञाने इति विशेषणं किमर्थं दत्तं? परौ भुवो अवज्ञाने इति सूत्रे अवज्ञाने इति विशेषणप्रधानात् ज्ञायते यदि परि उपसर्गपूर्वक भूधातोः अन्योऽपि अर्थो वर्तते। स च अर्थः कः? स च अर्थः विचार्यरूपः अर्थः धातूनाम् अनेकार्थत्वं भवति इति स्वीकारादेव परौ भुवो अवज्ञाने इत्यत्र अवज्ञाने इति विशेषणं संगतं भवति। तदेव लिखितम्। अतएव परौ भुवो अवज्ञाने इति संगच्छते। एतेन किं आयाति? एतेन आयाति एतेन अर्थात् परिभाव्य इत्यस्य विचार्य इत्यर्थकरणेन अथ च तिरस्कृत्य इत्यर्थकरणेन एतेन अर्थात् परिभाव्य इत्यस्य विचार्य इत्यर्थकरणेन और तिरस्कृत्य इत्यर्थकरणेन किं बुध्यते? एवं बुध्यते यत् ये प्राचीनाः वैयाकरणाः सन्ति तेषां ये ग्रन्थाः सन्ति तैः ग्रन्थैः गतार्थत्वम् अस्य लघुशब्देन्दुशेखर अस्य ग्रन्थस्य नास्ति।
चतो हि तेषां मुक्ति तिरस्कृत्य अयम इयं वैयाकरण सिद्धांत कौमुदी विरच्यते। तो वैयाकरण सिद्धांत कौमुदी ग्रंथस्य प्राचीन ग्रंथै अगतार्थत्वं बोध्यते। वैयाकरण सिद्धांत कौमुदी ग्रंथस्य प्राचीन ग्रंथै अगतार्थत्वं ततो हि तेषां मुक्ति तिरस्कृत्य अयं ग्रंथ आरभ्यते। वैयाकरण सिद्धांत कौमुदी ग्रंथ आरभ्यते। तर्हि प्राचीन ग्रंथै अगतार्थत्वम् अथ च मुनि विचार्य इत्यर्थकरणेन किं ज्ञायते? विचार्य इत्यर्थकरणेन ज्ञायते यत् वैयाकरण सिद्धांत कौमुदी स्वमूलात् युक्ता वर्तते। ततो हि मुनित्रय सम्मता वर्तते। अस्माकं ये प्रामाणिकाः आचार्याः त्रयः वर्तन्ते, पाणिनिः, अथ च कात्यायनः, अथ च पतञ्जलिः, एते ये त्रयः वैयाकरणाः वर्तन्ते प्रमाणभूत आचार्याः, एतेषां सम्मतिः वर्तते इति एतदपि ध्वन्यते विचार्य इत्यर्थकरणेन परिभाव्य इत्यर्थ। तर्हि परिभाव्य इत्यर्थकरणेन किं बोध्यते? बुध्यते परिभाव्य इत्यनेन परिभाव्य इत्यस्य विचार्य इत्यर्थकरणेन ज्ञायते यत् अस्य ग्रन्थस्य मौलिकत्वम् अस्ति। स्वमूलेन युक्ता अयं कौमुदी ग्रन्थः, युक्तः अयं कौमुदी ग्रन्थः, युक्ता इयं कौमुदी वर्तते। तथा च तिरस्कृत्य इत्यर्थकरणेन किं बुध्यते? तिरस्कृत्य इत्यर्थकरणेन बुध्यते यत् प्राचीनग्रन्थैः अस्य ग्रन्थस्य गतार्थत्वं नास्ति। तदेव लिखति नागेशभट्टः अत्र। एतेन अर्थात् परिभाव्य इत्यस्य तिरस्कृत्य अथ च विचार्य इत्यर्थकरणेन स्वग्रन्थस्य स्वकौमुदी ग्रन्थस्य प्राचीन ग्रन्थैः अगतार्थत्वम् असमूलत्वं च ध्वनितम्। अगतार्थत्वं ध्वन्यते, असमूलत्वं च ध्वनितं भवति। इदानीं प्रश्नः जागर्ति यत् दीक्षितेन लिखितं कि वैयाकरण सिद्धांत कौमुदीयं विरच्यते, इयं वैयाकरण सिद्धांत कौमुदी विरच्यते। इदं शब्दस्य निर्देशः, तर्हि इदं शब्दस्य प्रयोगः समीपवर्ती यद् वस्तु भवति तस्मिन् वस्तुनि इदं शब्दस्य प्रयोगो भवति। एतत् शब्दस्यापि प्रयोगः तत्रैव भवति। इदम् एतदो सन्निकृष्टे, इदं शब्दस्य प्रयोगः, एतत् शब्दस्य प्रयोगः समीपवर्ती यद् वस्तु भवति तस्मिन् वस्तुनि इदं शब्दस्य प्रयोगो भवति। तर्हि जिज्ञासा जायते यत् इयं निर्देशः कथम् अत्र वर्तते? चतो हि इदानीं तु कौमुदी लिखिता नास्ति, पुस्तकाकाररूपेण तु इदानीं वैयाकरण सिद्धांत कौमुदी नास्ति। तर्हि इदम् इति निर्देशः कथम्? इयं वैयाकरण सिद्धांत कौमुदी। तदानीम् उच्यते कि दीक्षितस्य बुद्धौ संपूर्णा अपि कौमुदी निर्मिता अस्ति। दीक्षितस्य बुद्धौ संपूर्णा कौमुदी वर्तते। तर्हि भाविनः यद्यपि विषयः भावी विषयः वर्तते तथापि बुद्धौ भावी विषयं बुद्धौ आनीय बुद्धौ या कौमुदी वर्तते तां कौमुदीमेव निर्दिशति भट्टोजी दीक्षितः यत् बुद्धिस्था या कौमुदी वर्तते तां कौमुदीं बहिष्करोमि, कौमुदी एव बहिः क्रियते मया भट्टोजी दीक्षितेन। तर्हि इयम् अर्थात् इयं बुद्धिस्था कौमुदी विरच्यते अर्थात् बहिः क्रियते, बहिः प्रकाश्यते। तदेव लिखति नागेशभट्टः, एतदेव लिखति कि भाविनोऽपि बुद्ध्या विषयीकरणादियम् इति निर्देशः। इदानीम् उच्यते यत् कौमुद्याः सह सादृश्यं कथमस्ति? तर्हि जे कौमुदी चंद्रिका भवति,
तर्हि इयं वैयाकरणसिद्धान्तकौमुदी या वर्तते सा कौमुदी इव कौमुदी अस्ति। चंद्रिका इव इयं वैयाकरणसिद्धान्तकौमुदी वर्तते। स सादृश्यं कथं क्रियते तर्हि उच्यते येन प्रकारेण चंद्रस्य कौमुदी चंद्रस्य चंद्रिका कौमुदी अर्थात चंद्रिका चंद्रस्य या कौमुदी वर्तते सा कौमुदी येन प्रकारेण क्लेशरूप संतापस्य सामकः वर्तते सामको भवति सामिका वा भवति तस्यां चंद्रिकायां क्लेशरूप सामकत्वं वर्तते। तेनैव प्रकारेण अस्यामपि कौमुद्यां क्लेशरूप संतापस्य सामकत्वं वर्तते। अर्थात अन्य वैयाकरण सिद्धांत कौमुदी भिन्ना अन्य जे व्याकरण ग्रंथा वर्तन्ते तैः ग्रंथैः वैयाकरण सिद्धांताः सारल्येन ज्ञातुम् अशक्याः सन्ति। सारल्येन ज्ञातुं न शक्यन्ते। अस्मात् कारणात् क्लेशेन वैयाकरण सिद्धांतानां ज्ञानं भवति तैः ग्रंथैः। अतः जे अन्य ग्रंथाः सन्ति तैः ग्रंथैः वैयाकरण सिद्धान्तस्य यद् ज्ञानं भवति तद् ज्ञानं क्लेशेन भवति। वैयाकरण सिद्धांत कौमुद्या कथं ज्ञानं भवति सारल्येन भवति। अतः सारल्येन ज्ञानं कारयितुं सारल्येन क्लेशरूप संतापस्य सामकत्वं वर्तते अस्यां वैयाकरण सिद्धांत कौमुद्यां। तदेव लिखति नागेशभट्टः कि सिद्धांत प्रकाशकत्वेन अति दुरूह ग्रंथांतरेभ्यः जे अन्य ग्रंथाः सन्ति तेभ्यः वैयाकरण सिद्धांत ज्ञाने क्लेशः भवति। अतः तं क्लेशं दूरीकरोति इयं वैयाकरण सिद्धांत कौमुदी। अर्थात सारल्येन वैयाकरण सिद्धान्तस्य ज्ञानं कारयति इयं वैयाकरण सिद्धांत कौमुदी। अस्मात् कारणात् क्लेशरूप संतापस्य सामकत्वम् अस्यां वैयाकरण सिद्धांत कौमुद्यां वर्तते। अस्मात् कारणादेव कौमुदी सादृश्यं दत्तमस्ति। अर्थात कौमुदी इव कौमुदी वर्तते। यथा चंद्रिका क्लेशरूप संतापस्य सामिका अस्ति तेनैव प्रकारेण इयमपि वैयाकरण सिद्धांत कौमुदी क्लेशरूप वैयाकरण सिद्धांत ज्ञानस्य क्लेशरूप संतापस्य सामकत्वम् अस्यां कौमुद्यां वर्तते। अस्मात् कारणादेव कौमुदी सादृश्यं दत्तमस्ति। इदानीम् उच्यते यत् एकः नियमः अस्ति विषयश्चाधिकारी च संबंधश्च प्रयोजनं विनानुबन्धं ग्रन्थादौ मंगलं नैव दृश्यते। अर्थात कश्चन ग्रंथः भवति तस्य ग्रंथस्य कश्चन विषयो भवति किंचित प्रयोजनं भवति कश्चन अधिकारी भवति कश्चन च संबंधो भवति। तर्हि अस्य कौमुदी ग्रंथस्य विषयः कः अस्ति प्रयोजनं किमस्ति अधिकारी कः वर्तते संबंधः कः वर्तते तद् इदानीं प्रतिपाद्यते। तद् लिखति अत्र नागेशभट्टः वैयाकरण सिद्धांता विषयाः। तो वैयाकरण सिद्धांताः जे वर्तन्ते ते सिद्धांताः अत्र विषयत्वेन वर्तन्ते। तथा च तज्ज्ञानं प्रयोजनं वैयाकरण सिद्धांत ज्ञानं प्रयोजनम् अस्ति अस्य ग्रन्थस्य। तो तज्ज्ञानं प्रयोजनं तथा च वैयाकरण सिद्धांत जिज्ञासु च वर्तते ज्ञातुम् इच्छा जस्य पार्श्वे वर्तते तादृशः यः जिज्ञासु स जिज्ञासु अधिकारी वर्तते।
तर्हि तज्जिज्ञासु अधिकारी तथा च प्रतिपाद्य प्रतिपादक भाव संबंध वर्तते इति लिखति नागेशभट्टः कि वैयाकरण सिद्धांता विषया तज्ज्ञानं प्रयोजनं तज्जिज्ञासी अधिकारी इत्यादि सूचितम् एतत् सर्वं सूचितम् अस्ति। अद्य एतावदेव स्यात्। भवद्भ्यः सर्वेभ्यः धन्यवादाः। पुनश्च अग्रिमायां कक्षायां अग्रिमं पाठं पाठयिष्यामि। धन्यवादः।